गणेशाय नमः। श्रीगुरुभ्यो नमः। श्री सरस्वत्यै नमः। संस्कृतभारती नवदेहली। गीतासोपानं प्रथमभागः। क्रोधपिशाचः। एकदा श्रीकृष्णः बलरामः सात्यकी च वनविहारार्थं गतवन्तः आसन्। वने ते मार्गभ्रष्टाः जाताः। निबिडं वनं प्रविष्टवन्तः। रात्रिः सञ्जाता। तैः रात्रिं यापयितुम् एकस्य वृक्षस्य अधः उपवेष्टव्यम् आपतितम्। रात्रौ रक्षणार्थम् एकैकः अपि पर्यायरूपेण एकं प्रहरं यावत् जागरितः भवेत्। तदा अन्याभ्यां द्वाभ्यां निद्रां कर्तुं शक्यते इति ते निश्चितवन्तः। प्रथमः पर्यायः सात्यकेः आसीत्। सः प्रहरी संस्थितः। यदा अन्यौ द्वौ निद्रां कृतवन्तौ तदा वृक्षतः एकः पिशाचः अवतीर्णवान्। सः सात्यकीं मल्लयुद्धार्थम् आहूतवान्। बहूनि कटुवचनानि उक्तवान् च। सात्यकिः तस्य कटुवचनानां कृते तादृशानि एव उत्तराणि दत्तवान्। यदा पिशाचः सात्यकेः शरीरे मुष्टिप्रहारं कृतवान् तदा सात्यकिः तदुपरि पादप्रहारं कृतवान्। पूर्णं प्रहरं यावत् तयोः मल्लयुद्धं प्राचलत्। तेन सात्यकेः शरीरे बहवः क्षताः सञ्जाताः। सः नितरां श्रान्तः। किन्तु तस्मिन् समये सहयोगिनोः उत्थापनस्य अपेक्षया निद्राकारणम् एव उचितम् इति विचिन्त्य सः निद्रां कृतवान्। द्वितीयः पर्यायः बलरामस्य आसीत्। तम् अपि पिशाचः मल्लयुद्धार्थम् आहूतवान्। कटुवचनैः निन्दितवान् च। मल्लयुद्धे महावीरेण बलरामेण अपि सा एव गतिः प्राप्ता। श्रान्तः सः अपि प्रहरान्ते निद्रां कृतवान्। तृतीये पर्याये श्रीकृष्णः सुरक्षानिमित्तम् आगतवान्। तम् अपि पिशाचः मल्लयुद्धार्थम् आहूतवान्। कृष्णः हसन्नेव युद्धं कर्तुम् आरब्धवान्। उक्तवान् च, भवान् बहु विनोदप्रियः इव भासते। मम निद्राम् आलस्यं च दूरीकर्तुमेव भवान् मित्रम् इव विनोदं कुर्वन् अस्ति इति। तदा पिशाचस्य बलं न्यूनं जातं। तस्य शरीरमपि सङ्कुचितं गतम्। अन्ते सः झिल्लिका इव लघुशरीरः जातः। तदा श्रीकृष्णः तं स्वस्य उत्तरीयस्य अञ्चले बद्धवान्। प्रातः यदा ते प्रस्थिताः तदा सात्यकिः बलरामः च पिशाचेन सह रात्रौ सञ्जातस्य मल्लयुद्धस्य वर्णनं कृतवन्तौ। तेन सञ्जातान् क्षतान् अपि दर्शितवन्तौ। श्रीकृष्णः हसन् पिशाचम् उत्तरीयस्य अञ्चलतः निष्कास्य करतले स्थापितवान्। उक्तवान् च, एषः अस्ति क्रोधपिशाचः। एतस्य प्रकृतिः एषा अस्ति। प्रत्युत्तरदानेन एषः वर्धते, उग्रतां च प्राप्नोति। किन्तु यदि उपेक्षां कुर्मः तर्हि सः स्वयमेव दुर्बलः भवति, लघुरूपं प्राप्नोति इति। क्रोधपिशाचस्य स्वस्वरूपं तदा ज्ञातवन्तौ सात्यकी बलरामौ। धन्यास्मि। स्वस्ति।